य नमः दत्तात्रेय ध्यानम् काषाय वस्त्रम् करदण्डधारिणम् कमण्डलम् पद्मकरेण शङ्खम् चक्रम् गदाभूषितभूषणाढ्यम् श्रीपादराजम् शरणम् प्रपद्ये आरति उवाच मालामन्त्रममम ब्रूही प्रियायस्मादहम् तव ईश्वरुवाच शृणु देवि प्रवक्ष्यामि मालामन्त्रमनुत्तमम् अस्य श्रीदत्तात्रेयमालामन्त्रस्य सदाशिव ऋषिः अनुष्ठुपछन्दः श्रीदत्तात्रेयो देवताः ्राम्बिषम् द्रिम् शक्तिः द्रुम् किलकम् द्रिम् कवचम् श्रीदत्तात्रेयावधूतप्रीत्यर्थे जपे विनियोगः अथ श्रीदत्तमालामन्त्रः प्रारम्भः ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बलोन्मुत्तपिशाच महायोगिने अवधूताय अनघाय अनसूयानन्दवर्धनाय अत्रिपुत्राय सर्वकामफलप्रदाय ॐ भवबन्धविमोचनाय आम् असाध्य साधनाय क्लीम् सर्वविभूतिदाय क्रौम् साध्याकर्षणाय ऐम् वाक्प्रदाय क्लीम् जगत्त्रय सौः सर्वमनः श्रीमहासम्पत्प्रदाय क्रौम् भूमण्डलाधिपत्यप्रदाय िरञ्जीविने वषट् वशि कुरु वशि कुरु वौषट् आकर्षय आकर्षय भूमि द्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठठ स्तम्भय स्तम्भय खेम् खेम् मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवार्य व्याधिन् विनाशय विनाशय दुःखम् हर हर दारिद्र्यम् विद्रावय विद्रावय देहम् पोषय पोषय चित्तम् तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बलोन्मत्तपिशाच महायोगिने अवधूताय अनघाय अनुसुयानन्दवरधनाय अत्रिपुत्राय सर्वकामफलप्रदाय ॐ भवबन्धविमोचनाय आम् असाध्यसाधनाय साधनाय ह्रीं सर्वविभूतिदाय क्रौं साध्याकर्षणाय ऐं क्लीञ्चकत्रय वशिकर्णाय सौः सर्वमरः शोभणाय श्रीमहासम्पत्प्रदाय ग्लौम् भूमण्डलाधिपत्यप्रदाय द्राञ्चिरञ्जीविने वषट् वशि कुरु वशि कुरु वौषट् आकर्षय आकर्षय भूमि द्वेषय विद्वेषय ट् उच्चाटय उच्चाटय ठठ स्तम्भय स्तम्भय खेम् खेम् मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखम् हर हर दारिद्र्यम् विद्रावय विद्रावय देहम् पोषय पोषय चित्तम् तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बलोन्मत्तपिशाच वेशाय महायोगिने अवधूताय अनघाय अनसूयानन्दवर्धनाय अत्रिपुत्राय सर्वकामफलप्रदाय ॐ भवबन्धविमोचनाय आम् असाध्य साधनाय ह्रीं सर्वविभूतिदाय क्रौं साध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः श्री श्रीमहासम्पत्प्रदाय भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशीकुरु वशि कुरु वौषट् आकर्षय आकर्षय भूमि द्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठ ठ स्तम्भय स्तम्भय खेम् खेम् मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय <laughs> परमन्त्र परयन्त्र परतन्त्राणि छिन्धि चिन्धि ग्रहम् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखम् हर हर दारिद्र्यम् विद्रावय विद्रावय देहम् पोषय पोषय चित्तम् तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने मलोन्मत्तपिशाच महायोगिने अवधूताय अनघाय अनसुयानन्दवर्धनाय अत्रिपुत्राय सर्वकामाफलप्रदाय ॐ भवबन्धविमोचनाय आम् असाध्यसाधनाय ह्रीं सर्वविभूतिराय क्रौं साध्याकर्षणाय ऐं वाग्प्रदाय क्लीं जगत्त्रय वशिकर्णाय सौः सर्वमरः क्षोभणाय श्रीमहासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय निश्चिरञ्जीविने वषट् वशि वशिकुरु वशी वंषट् आकर्षय आकर्षय भूमि द्वेषय विद्वेषय षट् उच्चाटय उच्चाटय ठ ठ स्तम्भय स्तम्भय खेम् खेम् मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखम् हर हर दारिद्र्यम् विद्रावय विद्रावय देहं पोषय पोषय चित्तम् तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बलोन्मुत्तपिशाच महायोगिने अवधूताय अनघाय अनसुयानन्दवर्धनाय अत्रिपुत्राय सर्वकामफलप्रदाय ॐ भवबन्धविमोचनाय आम् असाध्य साधनाय ह्रीं सर्वविभूतिदाय क्रौम् साध्याकर्षणाय ऐं वाक्प्रदाय क्लीं च गत्रय वशीकरणाय सौः सर्वमनः श्रीमहासम्पत्प्रदाय ग्लौम् भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशि कुरु वशि कुरु वंषट् आकर्षय आकर्षय भूमि विद्वेषय फट् उच्चाटय उच्चाटय ठ ठ स्तम्भय स्तम्भय खेम् खेम् मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखम् हर हर दारिद्र्यम् विद्रावय विद्रावय देहम् पोषय पोषय चित्तम् तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्र स्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बलोन्मत्तपिशाच महायोगिने अवधूताय अनघाय अनसूयानन्दवर्धनाय अत्रिपुत्राय सर्वकामफलप्रदाय ॐ भवबन्धविमोचनाय आम् असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रों अयम् वाक्प्रदाय जगत्रय वशिकर्णाय सौः सर्वमनः शोभणाय श्रीमहासम्पत्प्रदाय ग्रौम् भूमण्डलाधिपत्यप्रदाय द्राञ्चिरञ्जीविने वषट् वशी कुरु वशि कुरु वौषट् आकर्षय आकर्षय भूमि द्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठ ठ स्तम्भय स्तम्भय खेम् खेम् मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधिन्विनाशय विनाशय दुःखम् हर हर दारिद्र्यम् विद्रावय विद्रावय देहं पोषय पोषय चित्तम् तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने मलोन्मत्तपिशाच वेशाय महायोगिने अवधूताय अनघाय अनसूयानन्दवरधनाय अत्रिपुत्राय सर्वकामाफलप्रदाय म्भवबन्धविमोचनाय आम् असाध्य साधनाय ह्रीं सर्वविभूतिदाय क्रौं साध्याकर्षणाय ऐं वाक्प्रदाय क्लीं सौः श्रीमहासम्पत्प्रदाय ग्लौम् भूमण्डलाधिपत्यप्रदाय निश्चिरञ्जीविने वषट् वशि कुरु वशि कुरु वंषट् आकर्षय आकर्षय भूमि द्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठठ स्तम्भय स्तम्भय खेम् खेम् मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधिन्विनाशय विनाशय दुःखम् हर हर दारिद्र्यम् विद्रावय विद्रावय देहम् पोषय पोषय चित्तम् तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बलोन्मत्तपिशाच महायोगिने अवधूताय अनघाय अनसूयानन्दवर्धनाय अत्रिपुत्राय सर्वकामफलप्रदाय ॐ भवबन्धविमोचनाय आम् असाध्यसाधनाय ह्रीं सर्वविभूतिराय क्रौं साध्याकर्षणाय ऐं वाक्प्रदाय क्लीञ्च कत्रय वशिकर्णाय सौः सर्वमनः शोभणाय श्रीमहासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्राञ्चिरञ्जीविने वषट् वशी वशिकुरु वशि कुरु आकर्षय आकर्षय भूमि विद्वेषय पट् उच्चाटय उच्चाटय ठठ स्तम्भय स्तम्भय खेम् खेम् मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहम् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखम् हर हर दारिद्र्यम् विद्रावय विद्रावय देहम् पोषय पोषय चित्तम् तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बलोन्मत्तपिशाच महायोगिने अवधूताय अनघाय अनसूयानन्दवर्धनाय अत्रिपुत्राय सर्वकामफलप्रदाय ॐ भवबन्धविमो य आम् असाध्य साधनाय ह्रीं सर्वविभूतिदाय क्रौं साध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभणाय श्रीमहासम्पत्प्रदाय क्रौम् भूमण्डलाधिपत्यप्रदाय ्रां शिरञ्जीविने वषट् वशि कुरु वशि कुरु वंषट् आकर्षय आकर्षय भूमि द्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठठ स्तम्भय स्तम्भय खेम् खेम् मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखम् हर हर दारिद्र्यम् विद्रावय विद्रावय देहम् पोषय पोषय चित्तम् तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बलोन्मत्तपिशाच वेशाय अवधूताय अनघाय अनुसुयानन्दवर्धनाय अत्रिपुत्राय सर्वकामफलप्रदाय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौम साध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्रय वशिकर्णाय सौः सर्वमनः क्षोभणाय श्रीमहासम्पत्प्रदाय ग्लौम् भूमण्डलाधिपत्यप्रदाय द्राञ्चिरञ्जीविने वषट् वशि कुरु वशी कुरु आकर्षय आकर्षय भूमि द्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठ स्तम्भय स्तम्भय खेम् खेम् मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहम् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखम् हर हर दारिद्र्यम् विद्रावय विद्रावय देहम् पोषय पोषय चित्तम् तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बलोन्मत्तपिशाच विशाय महायोगिने अवधूताय अनघाय अनसुयानन्दवर्धनाय अत्रिपुत्राय सर्वकामफलप्रदाय ॐ भवबन्धविमोचनाय आम् असाध्य साधनाय ह्रीं सर्वविभूतिराय क्रौं साध्याकर्षणाय ऐं वाक्प्रदाय क्लीं च गत्रयवशीकरणाय सौः सर्वमनःक्षोभणाय श्रीमहासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय चिरञ्जीविने वषट् वशि कुरु वशि कुरु वौषट् आकर्षय आकर्षय भूमि द्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठठ स्तम्भय स्तम्भय खेम् खेम् मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधिन्विनाशय विनाशय दुःखम् हर हर दारिद्र्यम् विद्रावय विद्रावय देहम् पोषय पोषय चित्तम् तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा इति श्रीदत्तात्रेयोपनिषदे श्रीश्वरपार्वतीसंवादे श्रीदत्तमालामन्त्रः सम्पूर्णम्